येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति च नैर्गुणैर्महर्षिभिर्हरदिवं तौष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। वयम् अस्माकम् अन्तिमवर्गः सम्यक् न स्मरामि। प्रातरित्वा इति रूपं विवरणं कृत्वा वयं समापितवन्तः इति मन्ये। प्रातरित्वा इति प्रातःकाले यः गच्छति सः प्रातः एति इति प्रातरित्वा इति रूपम् अस्माभिः दृष्टमासीत्। तद् सूत्रमासीत् प्रातरित्वा इत्यादिकं तत्र एकक्षणं अन्येभ्यः दृश्यन्ते इति न नेडोशिकृति इति आसीत्। नेडोशिकृति इति आसीत्। रैट्, स्क्रीन् शेर् करिष्यामि। यस्, नेड्वशीकृति इति सूत्रपर्यन्तं वयं दृष्टवन्तः। तद् वस्तुतः सप्तमाध्यायस्य सूत्रं प्रकरणात् बहिरासीत्। तत्र आनुषङ्गिकं सूत्रं तद्विवरणं कृतवन्तः। तदनन्तरमपि इतोपि एकं सूत्रमस्ति, षष्ठाध्यायस्य चतुर्थपादस्य सूत्रमस्ति, विड्वनोरनुनासिकस्य आत् इति सूत्रम्। अग्रिमं सूत्रं विड्वनोरनुनासिकस्य आत् इति तत्र सूत्रमस्ति। तत्र एकवारं पश्यामः। एकक्षणम् अहम् अत्र उद्घाटयामि। विड्वनोरनुनासिकस्य 298 298 विड्वनोरनुनासिकस्य यस्, विट्वनोः अनुनासिकस्य आत् इति त्रिपदं सूत्रम्। विट्वनोः अनुनासिकस्य आत् इति त्रिपदं सूत्रं षष्ठाध्यायस्य अस्ति। आनुषङ्गिकं सूत्रं सन्दर्भानुसारम् अत्र आगतमस्ति। विट्वनोः इति, विट् इति वन इति द्वयं परे अस्ति चेत् प्रत्ययौ द्वौ। विट्वनोः इति विट् च वन् च तयोः इतरेतरयोगद्वन्द्वः। विट्वनोः तयोः विट्वनोः तत्र सप्तम्यन्तं सप्तमी द्विवचनम्, अनुनासिकस्य षष्ठी तद् एकवचनम्, आत् इति पञ्चमी एकवचनं। तर्हि तत्र सूत्रार्थः कः इति नलोपः इति अनुवर्तते। नलोपप्रातिपदिकान्तस्य इति नलोपः इति स्नान्नलोपः, क्षम्यतां, स्नान्नलोपः इति सूत्रात् नलोपः इत्यनुवर्तते। अङ्गस्य असिद्धवदत्राभात् इति अधिकारद्वयं षष्ठाध्यायस्य सूत्रमस्ति। तत्र सूत्रार्थः अस्ति विटि वनि च प्रत्यये परतः, विटि विट् प्रत्यये परे वन् प्रत्यये च परे परतः अनुनासिकान्तस्य अङ्गस्य आकारः आदेशः भवति इति अस्ति। तत्र यथा तत्र अब्जा गोजा ऋतजा द्रिजा इत्यादि उदाहरणानि काशिकायां दत्तानि सन्ति, परन्तु वयं तु कौमुदीं पश्यामः। विटि वनि च प्रत्यये परतः अनुनासिकान्तस्य अङ्गस्य, यस्य अङ्गस्य अनुनासिकः भवति अन्ते, तस्य स्थाने किं भवति, आकारः इति आदेशः भवति इति। यदा जन इति धातुः अस्ति, तत्र पश्यतु अब्जा गोजा ऋतजा इत्यादिषु जन धातुः अस्ति। जन धातुः अस्ति चेत् तत्र नकारः अनुस्वारः अनुनासिकः, तस्य अनुनासिकस्य नकारस्य स्थाने आकारः आदेशः भवति चेत् अद्रिजा इत्यादि रूपाणि भवन्ति। अद्रौ जाता इति
अद्रिजा इत्यादि प्रयोगाः भवन्ति। तद् अहम् उक्तवान्। एतस्य उदाहरणानि काशिकायाः। अस्माकं विषयः किञ्चित् भिन्नः, तेन वयं तत्र गच्छामः। तर्हि बिट् वनि च तत्र अनुनासिकस्य आत् स्यात् इति केवलम् अत्र कौमुद्यां कः अर्थः दत्तः अस्ति? अनुनासिकस्य आत् स्यात्। अन्यत् सर्वं बिट् वनोः अनुनासिकस्य आत् स्यात् इति अस्माभिः सूत्रार्थः पूर्णं करणीयः अस्माभिः इत्यर्थः। तत्र पश्यतु, अनुनासिकस्य आत् स्यात्, विजायत इति विचावा, ओण्र अवावा, विच् रोट् रेट् सुगण, एते सर्वे शब्दाः तत्र एवं निष्पन्नाः शब्दाः सन्ति। एकैकं शब्दं वयं पश्यामः। सूत्रार्थः तु स्पष्टः जातः। सूत्रार्थः स्पष्टः। विट् वनोः, विट् प्रत्यये परे वन् प्रत्यये च परे अनुनासिकान्तस्य अङ्गस्य किं भवति? आत्, अर्थात् आकारः आदेशः भवति इत्यर्थः। आकारः आदेशः भवति। तर्हि तत्र पश्यामः वयम् अग्रे। तत्र किं प्रथमम् उदाहरणं किम् अस्ति? प्रथमम् उदाहरणमस्ति विजायत इति विजावा इति। विजायत इति विजावा, विशेषरूपेण उत्पन्न इति इत्यर्थे तत्र विजायत इति शब्दः, विजायत इति विचावा इति शब्दः विशेषेण जायते, विशेषेण जातः, विशेषेण जातः इत्यर्थे विजावा इति प्रयोगः भवति। विजावा इति अस्ति। पुत्रः पौत्रः इत्यादि, यदा पुत्रपौत्री इत्यादि यदि भिन्न भिन्न अर्थेषु एतस्य प्रयोगः भवति। वि उपसर्गपूर्वक जन धातोः निष्पन्नः शब्दः। वि उपसर्गपूर्वक जन धातोः विजावा इति शब्दः भवति। तत्र यदा अत्रापि एकं किञ्चित् वक्तव्यमस्ति। वन्, विट् वन् इत्यादि वनिप् प्रत्ययः तु सामान्यं लौकिकप्रयोगेषु भवत्येव, परन्तु यदा विट् प्रत्ययः इति आत्वम् इत्युक्ते वैदिकप्रक्रियायाः विषयः सः, तद् वस्तुतः लौकिके अधिकं न दृश्यते। तर्हि अस्तु, तर्हि जनधातु, जनधातुं वयं पश्यामः एकवारं। जनधातु इतः पूर्वम् आगतं वा इति न स्मरामि अहं। वि उपसर्गपूर्वक जनधातु, जन प्रादुर्भावे इति अस्ति। जनने जन प्रादुर्भावे, तत्र प्रादुर्भावे इति जनने एतत् स्वीकुर्मः। जन प्रादुर्भावे इति जायते इति, तत्र विजायते इति अर्थः अस्ति खलु। विजायते, जायते, जायते, जायन्ते इति जन प्रादुर्भावे इति धातोः निष्पन्नः शब्दः। जनधातु जनि प्रादुर्भावे दिवादिगणे आत्मनेपदी सकर्मक धातु सेट्। तत्र पुनः अग्रे किमस्ति? अग्रे पश्यामः। तत्र वि इति उपसर्गः, वि उपसर्गपूर्वक वि उपसर्गपूर्वक जन धातु, वि उपसर्गपूर्वक जन धातु। तस्मात् वि उपसर्गपूर्वक जन धातोः अन्येभ्योऽपि दृश्यन्ते, अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण तत्र वनिप् प्रत्ययः, वनिप् प्रत्ययः भवति। वनिप् प्रत्ययः भवति। वि उपसर्गपूर्वक जन धातु, तस्मात् वनिप् प्रत्ययः भवति। वनिप् प्रत्यये किं किं भवति? वनिप् प्रत्यये वि अनन्तरं जन, अनन्तरं वनिप् प्रत्यये किं किं? तत्र पकारस्य संज्ञा भवति, इकारस्य उच्चारणार्थत्वं भवति, वन इति भवति। तर्हि विजन, विजन वन इति भवति। विजन वन इति भवति। वयम् एतद् सर्ग इति एवं कुर्मः। विजन वन इति भवति।
विजन वन इति स्थिते तत्र विड्वनोरनुनासिक नेड्वशि कृति इति इट्टागमः इट् भवितुमर्हति आर्धधातुकस्य इड्वलादेः इति, परन्तु तस्य निषेधः अस्ति। नेड्वशि कृति इति निषेधः भवति। विजनवन इत्येव भवति। विड्वनोरनुनासिकस्य आत् इति सूत्रेण अनुनासिकः जनधातोः नकारस्य किं भवति? अत्र वन प्रत्ययः परे अस्ति विड्वनोः इति नियमः। तर्हि तत्र वन जनधातोः नकारस्य स्थाने आकारादेशः भवति। अत्र आकारादेशः भवति, नकारस्य स्थाने आकारादेशः। तर्हि वीज इति भवति, वीज इति भवति, नकारस्य स्थाने आकारादेशः भवति, अनन्तरं वन इति भवति। एवं भवति। वीज आ अर्थात् नकारस्य स्थाने आकारादेशः भवति। तर्हि वीज आ अनन्तरं वन इति भवति। सवर्णदीर्घः भवति। वीज आ वीजावन इति भवति। वीजावन वीजावन इति भवति। कोऽपि ध्वनिः कस्यापि आयाति, कृपया भवन्तः म्यूट् कुर्वन्ति चेत्। विजावन इति तिष्ठति, विजावन इति अभवत्। विजावन इति स्थिते तत्र राजन् शब्दस्यैव राजा राजानौ राजानः इव राजन् शब्दस्यैव विजावा विजानौ विजावानौ विजावानः इति तत्र तस्मात् सुप्रत्ययः भवति। तावत् प्रक्रियां भवन्तः अनन्तरं तत् पश्यन्तु। कारणम् इदानीं हलन्तपुल्लिङ्गप्रकरणस्य सर्वप्रक्रियाः वक्तव्यमिति कष्टं भवति। यदा राजन् शब्दं पश्यतु, राजन् शब्दस्य एव अत्रापि प्रक्रिया भवति। तर्हि तत्र उपधा दीर्घः अनन्तरं नलोपप्रातिपदिकान्तस्य नकारलोपः इत्यादिकं भूत्वा तत्र किं भवति? सुप्रत्ययस्य लोपः भवति। विजावा इति प्रथमा एकवचनं रूपं भवति। प्रथमा एकवचनं रूपं विजावा इति तत्र रूपं भवति। एवं तत्र प्रयोगः। एतस्मिन् विजावा इति सिद्धरूपं भवति। तत्र विजावा इति प्रथमा एकवचनस्य रूपं भवति। तावदेव एकं रूपमस्ति। तत्र विजायत इति विजावा इति सिद्धरूपं। तत्र अग्रिमम् अत्र ओण्र् इति अस्ति। ओणति अपनयति इत्यर्थे ओण्र् अपनयने इति धातु। तस्मात् ओणति इति क्रियापदमस्ति। वयम् एकवारं पश्यामः, तद् क्रियापद तत्र धातुं पश्यामः। ओण् अपनयने इति अस्ति। पश्यतु, एतद् धातु इतः पूर्वं न आगतमस्ति, इदानीं प्रथमवारम्। ओण्र् अपनयने इति। ओणति टु रिमूव्, टु डिस्कार्ड्, टु पुश् अवे इत्यादिषु अर्थेषु धातु अस्ति ओण् धातु। ओणति, ओणतः, ओणन्ति, ओणसि, ओणधः, ओणथ, ओणामि, ओणावः, ओणामः इति सिद्धरूपं भवति। तस्य भ्वादिगणे अस्ति, परस्मैपदी सकर्मकधातुः अस्ति सेट्। ओणति इति नवीनः शब्दः। इतः पूर्वं वयं न दृष्टवन्तः। तत्र यः अपनयति, यः अपनयति, ओणति, हटाने वाला इत्यर्थे तत्र ओण्र् अपनयने इति धातु तस्य अनुबन्धलोपादिकं भूत्वा ओण इति अवशिष्येत। केवलधातुतः अपि भवति इति अस्माभिः पूर्वमेव दृष्टम्, अन्येभ्योऽपि दृश्यन्ते इत्यनेन। तत्र ओण्र् अपनयने तत्र मूलधातुः अस्ति, किं भवति? ओ न।
ओण इति धातु मूलधातु भवति, अन्येभ्योऽपि दृश्यते इति सूत्रेण तत्र वनिप्पु प्रत्ययः एवं भवति, वनिप्पु प्रत्ययः भवति, ओण वनिप् इति भवति। तस्य पुनः इकारस्य पकारस्य च लोपे तत्र किं भवति, ओ न ओण इति भवति, अनन्तरं वन इति भवति, ओण वन इति भवति। ओणवनिप् इति अलौकिकविग्रहः, ओणवन इति भवति। तत्रापि एवमेव पूर्वसूत्रस्य स्मरणम् अस्माभिः कर्तव्यम्। अर्धधातुकस्य इड्वलादेः इति डागमः भवितुमर्हति। नेडोषि कृते इति सूत्रेण तत्र तस्य लोपः, तस्य निषेधः भवति। ओणवन विड्वनोरनुनासिकस्य इत्स्यादिति सूत्रेण तत्र ओण इत्यस्य णकारः अनुनासिकः, तस्य स्थाने किं भवति, आकारः आदेशः भवति, आकारः आदेशः भवति। तर्हि णकारस्य स्थाने आकार आदेशे ओ आ वन इति भवति, ओ आ वन इति भवति। ओ आ वन इति स्थिते तत्र स्पष्टमस्ति, ओ प्लस् आ एचोयवायावः इति सूत्रेण तत्र किं भवति, अव आदेशः भवति ओकारस्य स्थाने। ओकारस्य स्थाने अव आदेशः भवति चेत् ओकारस्य स्थाने अव आदेशः, तर्हि अव आ अनन्तरं वन एवं भवति। अव आ तत्र वन इति भवति। तर्हि इदानीं सर्वं मिलित्वा किं भवति, संहितायाम् अवावन इति भवति। किं भवति, आ वा व न इति प्रातिपदिकं भवति। अवावन् इति प्रातिपदिकं भवति। अवावन् इति प्रातिपदिकात् सुप्रत्ययः, अवावन् इति सुप्रत्ययः। एवं राजन् शब्दस्यैव, नकारान्त राजन् शब्दस्यैव अत्रापि किं भवति, अवावा इति सुप्रत्ययस्य लोपः, उपधादीर्घ नकारस्य लोपः सर्वं भूत्वा अवावा इति भवति। अवावा इति, अवावा अवावानौ अवावानः, अवावानम् अवावानौ अवाव्नः इति सिद्धरूपं भवति, अवाव्नः। यदा राज्ञः इव, राजन् शब्दस्य राजा राजानौ राजानः, राजानं राजानौ राज्ञः इव अत्रापि अवा
क्षम्यतां मम काचित् नेट् समस्या जाता पुनः अग्रे गच्छामः अस्माकं विषयः आसीत् इदानीं पश्यामः सम्यक् श्रूयते वा मम ध्वनिः श्रूयते सम्यक् एकक्षणम् अहं मम इंटरनेट कनेक्शन किञ्चित् चेंज कुर्वन् अस्मि एकक्षणं जस्ट् अस्तु तत्र एवमस्ति अग्रिमम् उदाहरणम् अस्ति ओण् रावावा अभवत् विच् प्रत्ययान्त रोट् अनन्तरं रेट् इति शब्दद्वयं तत्रापि नवीनधातुः अस्ति इतः पूर्वम् अस्माभिः दृष्टं नास्ति तत्र प्रथममस्ति रोट् इति रेट् इति द्वयं मिलित्वा द्रष्टुम् एक ऋषधातोः षकारान्त ऋषधातोः अनन्तरं ऋषधातोः रूपाणि भवन्ति के के एकं प्रथमं तु ऋषधातुं पश्यामः ऋष इति धातु ऋषधातु अस्ति एकवारं पश्यतु ऋष इति धातु तत्र एवमस्ति ऋष हिंसायाम् इति अस्ति ऋषिहिंसायां रोषति रोषति उभयोरपि धातोः समानः अर्थः रोषति रेषति हिनस्ति इत्यर्थः हिंसायाम् इति एकक्षणम् एवं रूपं भवति रोषति पश्यतु रोषति इति एकं रूपं यदि ऋष धातु अस्ति चेत् रेषति इति भवति अर्थः समानः ऋष धातु अस्ति चेत् रेषति इति रोषति इति रूपद्वयं ऋष रोषति ऋष रेषति इति मारयति इत्यर्थे एतस्य टु किल् टु डिस्ट्राय् टु हर्ट् इत्यादिषु अर्थेषु एवं भवति ऋष इत्यपि अस्ति ऋष भवति चेत् एवं भवति ऋष क्षम्यताम् ऋष धातुमपि एकवारं दर्शयामि अहम् एकक्षणं मुद्रणे समस्या ऋषधातोः अपि ऋषधातोः रेषति इति सिद्धरूपं भवति ऋषिहिंसायां तत्रापि एवमेवं भवति रेषति इति पश्यतु रेषति इति रूपं भवति इति रूपद्वयं धातुद्वयं धातुद्वयोः परिचयः ऋषधातु अनन्तरं ऋषधातु तत्र कथं भवति तत्र रोषति इति अथवा हिनस्ति इति रोट् रेषति अथवा हिनस्ति इति रेट् इति शब्दद्वयं व्युत्पद्यते अत्र तत्र एकवारं तत्रापि प्रक्रियाम् एकवारं दृष्ट्वा वयं गच्छामः विच् प्रत्ययान्तः शब्दः मूलधातु अस्ति ऋष तत्र ऋष एकरूपं पश्यामः चेत् पर्याप्तं भवति ऋष धातु धातोः मुद्रणं किञ्चित् समयं स्वीकरोति इति क्षम्यताम् ऋष इति ऋष धातु ऋषधातोः कः प्रत्ययः अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण विच् प्रत्ययः ऋषधातोः विच् प्रत्ययः ऋष विच् इति भवति तत्र पुनः किं किं भवति विच् इत्यत्र चकारस्य हलन्त्यम् इति सूत्रेण संज्ञालोपः इकारस्य उच्चारणार्थलोपः तदनन्तरं वकारस्य वेरवृत्तस्य इति सूत्रेण लोपः भवति तर्हि सर्वापहारी अस्ति सर्वापहारी प्रत्ययः अस्ति तेन कारणेन किमपि न अवशिष्यते केवलं ऋष इत्येव भवति अन्यत् सर्वं अन्यस्य सर्वस्य तत्र लोपः जातः तदनन्तरं किं भवति ऋष इति अवशिष्येत
ऋष इति भवति सर्वापहारी अस्ति तत्र पुनः प्रत्ययलक्षणेन तत्र अर्धधातुकं भवति तथा तत्र उपधाभूतस्य इकारस्य अनन्तरं ऋष धातुः अस्ति चेत् उकारस्य तत्र किं भवति तत्र पुगन्तलघुपथस्य इति गुणः भवति चेत् तत्र ऋष इत्यस्य स्थाने तत्र किं भवति रेष इति भवति रेष इति रेष रेष इति भवति यदा ऋष धातुः अस्ति चेत् तत्र किं भवति ऋष धातुः अस्ति चेत् रोष इति भवति इति उभयतापि करणीयं रेष इति भवति रेष इति भवति चेत् पुनः सुप्रत्ययः भवति इदानीं प्रातिपदिकम् अभवत् रेष इति प्रातिपदिकं रेष इति प्रातिपदिके सति तस्मात् पुनः सुप्रत्ययः भवति रेषसु इति भवति हल्ङ्याभ्यो दीर्घासुतिस्य पृक्तं हल इति सूत्रेण सुप्रत्ययस्य लोपः भवति चेत् रेष इत्येव तत्र भवति रेष इत्यस्य पुनः किं भवति रेष इति स्थिते तत्र सुप्रत्ययस्य लोपः झलां जशोन्ते इति सूत्रेण षकारस्य स्थाने जस्त्वे डकारः भवति डकारः भवति तत्र झलां जशोन्ते इति सूत्रेण तत्र सन्धिनियमः रेड इति भवति रेड इति भूत्वा तत्र पुनः किं भवति रेड इति भूत्वा वावसाने इति सूत्रेण चर्त्वं भवति वैकल्पिकं चर्त्वं तर्हि तत्र रेट् इति रूपं भवति एकं रूपं भवति इति वैकल्पिकमस्ति रेट् इति अथवा रेड इति भवति इति इतयोः द्वयोः एवमेवं यदि ऋष धातुः अस्ति चेत् रोट् और रोड इति भवति एवं प्रक्रिया भवति एवं भवति रेट् रेड इति रेषौ रेषः रेषं रेषौ रेषः इत्यादि सिद्धरूपं भवति यदि ऋष धातुः अस्ति रोट् रोड रोषौ रोषः रोषं रोषौ इत्यादि तत्र सिद्धरूपाणि भवन्ति एवं रोषारोढ्भ्याम् इत्यादि सिद्धरूपं भवति तत्र इति तद् एवं तस्य विवरणं समाप्तं सुष्ठु गणयति इति सुगण इति शब्दः सुष्ठु गणयति इति सुगण इति शब्दः भवति सुष्ठु गणयति इति सुगण तत्र किम् अस्ति सुष्ठु गणयति इति गणसंख्याने इति धातु गणधातु गणसंख्याने इति धातु अस्ति गणयति गणसंख्याने इति चुरादिगणे धातु अस्ति गणनां करोति इति यदा यः उत्तमं गणनां करोति सः सुगण इति तस्य नाम सुगण इति तस्य प्रयोगः उत्तमं गणयति इति सुष्ठु गणयति इति सुगण गणसंख्याने इति धातु चुरादिगणे अस्ति गणयति गणयतः गणयन्ति इति उभयपदी अस्ति गणयते गणयते गणयन्ति इत्यपि रूपमस्ति तत्र एवमस्ति निच् प्रत्ययः भवति न निच् प्रत्ययान्त शब्दः गणयति अस्ति खलु तत्र निच् प्रत्ययान्तः शब्दः अस्ति इति कृत्वा सु उपसर्गपूर्वक गणि इति अस्ति तत्र गणि इति तत्र कॉमन नियमः अस्ति वयं जानीमः यदि निच् भवति चेदपि नेरनिठि इति सूत्रेण तस्य निचः लोपः भवति तथापि प्रक्रिया दृष्ट्या अहं दर्शयामि तत्र सु इति उपसर्गपूर्वक गण इति धातु गण धातु भवति तत्र गण धातोः तत्र किं भवति निच् भवति चेत् सुगणि इति भवति निचन्त शब्दः सुगणि इति भवति सुगणि इति स्थिते तत्र अन्येभ्योऽपि दृश्यते इति सूत्रेण तत्र विच् प्रत्ययः भवति सुगणि विच् इति तिष्ठति सुगणि विच् इति तिष्ठति अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण तदनन्तरं तत्र अन्य सर्वलोपी अस्ति सर्वलोपः भवति चेत् तस्य सर्वापहारी प्रत्ययः तत् किमपि न अवशिष्यते
गणि इत्यस्य इकारः अस्ति णिच् तस्यापि नेरनिडि इति सूत्रेण तस्य इकारस्य लोपः अपि भवति। तर्हि अवशिष्यते सुगण इति अवशिष्यते। सुगण इति भवति, इति प्रातिपदिकं भवति। सुगण इति प्रातिपदिकं भवति, तस्मात् सुप्रत्ययः भवति। सुप्रत्ययस्य तत्र लोपे, सुप्रत्ययस्य लोपे सुगण इत्येव भवति। सुगण इति प्रातिपदिकं भवति। सुगण इति प्रातिपदिकं भवति। सुगण, सुगणौ, सुगणः, सुगणं, सुगणौ, सुगणः, सुगणा, सुगणभ्याम् इत्यादि रूपाणि भवन्ति। एवं तस्य सिद्धरूपं भवति। सुगण, सुगण, सुगणौ, सुगणः, सुगणं, सुगणौ, सुगणः, सुगणा, सुगणभ्यां, सुगणभिः इत्यादि सिद्धरूपं भवति। एवम् एतेन सह तत्र विद्वनोरनुनासिकस्य आत् इति सूत्रस्य विवरणम् अत्र समाप्तम्। तदनन्तरं पुनः एतत् वयम् इतः पूर्वं तत् सूत्रं दृष्टवन्तः। किं सूत्रमासीत् तत्र सत्सु द्विषत् इति सूत्रं वयं दृष्टवन्तः पूर्वं। तस्य सत्सु द्विषत् द्रुह दुह युज विद भिद छिद जिनि इत्यादि सूत्रं वयं दृष्टवन्तः। तस्यैव विस्तारः अस्ति क्युप् च इति सूत्रम्। इदानीं वयं पुनः प्रकरणम् आगतवन्तः। अस्माकं यथा पूर्वं यदा तृतीयाध्यायस्य द्वितीयपादस्य प्रकरणम् अनुवर्तते षट्सप्ततितमं सूत्रं क्युप् च इति सूत्रम्। क्युप् च इति सूत्रम् इदानीं भवन्तः द्रष्टुं शक्नुवन्ति। तत्र किं किम् अस्ति इति छन्दसि इति तत्र अस्ति। अनन्तरं पुनः छन्दसि इति अनुवृत्ति आवश्यकता नास्ति इति मन्ये तत्र, कारणं एतद् लौकिकप्रयोगः उपसर्गे अपि सुपि कृत् इति सर्वम् अनुवर्तते। क्युप् इति प्रथमान्तं पदं, च इति अव्ययम्। अन्येभ्यो विदृश्यन्ते इति सूत्रात् दृश्यते इति अनुवर्तीकरणीयः भवति। तत्र किञ्चित् वचनविपरिणामः करणीयः। तत्र अन्येभ्योऽपि दृश्यन्ते इति बहुवचनमासीत्, अत्र अन्येभ्योऽपि ततः दृश्यते इति अनुवृत्तिं कृत्वा तत्र वस्तुतः किं करोति तत्र एकवचनेन विपरिणमते। तर्हि दृश्यते, क्युप् च दृश्यते इति अर्थः भवति। तत्र धातुभ्यः, सर्वधातुभ्यः, सोपपदेभ्यः, निरुपपदेभ्यश्च छन्दसि भाषायां च क्युप् प्रत्ययो भवति इति सामान्यं सूत्रम्। स्पष्टार्थः काशिकायाम् अस्ति। सर्वधातुभ्यः, तदपि कीदृश, स उपपदेभ्यः, सोपपदेभ्यः, उपपदसहित सर्वधातुभ्यः, उपपदरहित सर्वधातुभ्यः किं भवति, छन्दसि भाषायां च क्युप् प्रत्ययः भवति इति तत्र विवरणम् अस्ति। सर्वधातुभ्यः सोपपदेभ्यः एवं करणीयं भवति। सोपपदेभ्यः निरुपपदेभ्यश्च सर्वधातुभ्यः छन्दसि भाषायां च क्युप् प्रत्ययः भवति इति सूत्रार्थः अत्यन्तं स्पष्टः। अत्र किञ्चित् एवं विवरणमस्ति सिद्धान्तमनोरमायाम्। अयमपि दृश्यते इति उक्तं, स्पष्टम्। अस्तु, नाम सस्सुद्विष इति सूत्रस्य इत्युक्तस्यैव प्रपञ्चः इति एकं वाक्यं तत्र विशिष्टं दत्तमस्ति। इत्युक्ते तस्य अर्थः सस्सुद्विषत् इति सूत्रं वयं पूर्वं पठितवन्तः, तस्यैव सूत्रस्य विस्तारः। अर्थात् तत्र यदुक्तं तत् सर्वम् अत्रापि भवितुम् अर्हति इति तत्र किमस्ति, तस्यैव विस्तारः अत्र अस्ति इति एतस्य आशयः पूर्वसूत्रस्य। अस्तु, नाम तत्र प्रत्ययः अस्ति क्युप् प्रत्ययः। अनेन सूत्रेण क्युप् प्रत्ययः विधीयते। क्युप् प्रत्यये तत्र किं भवति, क्युप् प्रत्ययः अपि तत्र क्युप् प्रत्यये सर्वापहार प्रत्ययः अस्ति। सर्वेषामपि वर्णानां लोपः भवति खलु। प्रत्ययः
प्रत्ययः क्युप् अस्ति, पकारस्य संज्ञालोपः भवति, तदनन्तरं पुनः ककारस्य अपि संज्ञालोपः भवति, इकारस्य उच्चारणार्थलोपः भवति, अवशिष्यते तत्र पुनः व इति अवशिष्येत, तस्यापि व इति अवशिष्येत, तस्यापि व वेरपृक्तस्य इति सूत्रेण तस्यापि लोपः भवति, अन्ततो गत्वा एवं भवति, शून्यं भवति। सर्वापहार प्रत्ययः अस्ति क्युप् प्रत्ययः, सर्वापहारी भवति। तर्हि किमपि न अवशिष्येत, परन्तु तेन लाभः कः अस्ति, कित् अस्ति इति कृत्वा गुणवृद्धिनिषेधः भवति। क्युप् प्रत्ययः अस्ति, ककारः इत्यस्ति खलु, ककारः इत्यस्ति चेत् किं भवति, किङ् इति च इति सूत्रं भवन्तः स्मरन्तु। तत्र किं भवति, कित् कित् अस्ति चेत् प्रत्ययस्य किं भवति, गुणवृद्धिनिषेधः भवति, गुणवृद्धिनिषेधः भवति। पित् अस्ति इति कृत्वा तुकागमः भवति, ह्रस्वस्य पिति कृति तुक् इति तुकागमः भवितुमर्हति इति एतस्य। अन्यथा भवन्तः सर्वापहारी प्रत्ययः किमर्थं, प्रत्ययं कृत्वा भवान् सर्वशब्दवर्णानामपि लोपमपि करोति, वृथा प्रातःकाले अस्मान् उत्थाप्य वृथा कष्टं जनयति इति मा चिन्तयतु, तथा नास्ति। एकैकवर्णस्यापि तत्र एकैकलाभः भवति। तत्र कित् अस्ति इति गुणवृद्धिनिषेधः, तत्र पकारः अस्ति इति कृत्वा ह्रस्वस्य प्रतिकृति तुक् इति तुकागमः भवितुमर्हति, व इति स्वरनिमित्तमस्ति। तर्हि एवं तत्र लाभाः सन्ति इति सामान्यतः तस्य सूत्रस्य विवरणं। विवरणोत्तरम् इदानीं वयं तत्र उदाहरणत्रयम् अस्ति। उखास्रत्, पर्णध्वत्, वाहभ्रट् इति अस्ति। भवन्तः यदा मम सूत्रविवरणसन्दर्भे वा कुत्रचित् प्रक्रियासन्दर्भसमये मम मुखतः कश्चन दोषः भवति चेत् भवन्तः एव तत् अहम् अर्धनिद्रायां वदन् अस्मि। उखास्रत्, कारणम् अहम् इदानीं 2-3 गृहम् आगतवान्। उखास्रत् पर्णध्वत् वाहभ्रट् इति उदाहरणत्रयम्। उखास्रत् इति अस्ति, उखास्रत् इति सरलं। तत्र किमस्ति, उखायाः स्रंसते, उखा इति पात्रविशेषः, उखा इति पात्रविशेषः, उखायाः बर्तन् इत्यादिकं वयं वदामः खलु, तद् उखा इत्युच्यते। उखास्रत् स्रंस धातु वयम् इतः पूर्वं दृष्टवन्तः। स्रंसु कस्मिन् अर्थे स्रंसु धातु, स्रंसु धातु स्रंसु अवस्रंसने, स्रंसु इतः पूर्वं दृष्टं वा, धातु आगतं वा स्मरन्ति? आगतमिति मन्ये, वयम् इतः पूर्वं दृष्टवन्तः। वसुस्रंसु ध्वंसु अनुडुहाब्दः इति सन्दर्भे अहम् उक्तवान् आसम्। गाण्डीवं स्रंसते हस्तात्, मुखं च परिशुष्यते, वेपधुश्च शरीरे मे रोमहर्षश्च जायते इति भगवद्गीता। तत्र स्रंसु धातु, तर्हि वयं पूर्वं दृष्टवन्तः स्रंसु धातु, स्मरामि, पश्यतु। तथापि एकवारं भवतां स्मरणाय दर्शयामि। स्रंसु अवस्रंसने भुवादिगणे अस्ति, आत्मनेपदी, तत्र पश्यतु, तत् गाण्डीवं स्रंसते हस्तात् इति उदाहरणमपि अस्ति, स्रंस धातु, रैट्। तर्हि उखायाः स्रंसते इति, स्रंसु अवस्रंसने इति धातु, उखायाः इति पञ्चमी, उखायाः इति पञ्चमी। उखायाः पञ्चमी भवति चेत् कथं भवति वयं पश्यामः। अलौकिकविग्रहं पश्यामः। उखा अनन्तरं किम् अस्ति, ङस् प्रत्ययः, ङसि प्रत्ययः, ङसि इति प्रत्ययः भवति। उखा ङसि, उखा ङसि, अनन्तरं कः धातुः अस्ति, स्रंस धातुः अस्ति, स्रंस धातु। तर्हि अलौकिकविग्रहम् एवं भवति, स्रंस स्रंस इति भवति, एवं भवति। उखा ङसि इति, अनन्तरं स्रंस धातु, स्रंस धातोः कः प्रत्ययः अनेन सूत्रेण, क्युप् प्रत्ययः। एवम् अलौकिकविग्रहः। इदानीं सर्वलोपादिकं भूत्वा किं भवति, इदानीं क्युप् इत्यस्य सर्वलोपः भवति,
तदनन्तरं नसि प्रत्ययस्य लोपः भवति। एतत् सर्वं भवति चेत् तत्र किं भवति? उपपदसमासः भवति, प्रातिपदिकसंज्ञा भवति, प्रातिपदिकसंज्ञा भवति, विभक्ति तस्य लोपः भवति। उख एकक्षणम्। उखा श्रंस इति प्रातिपदिकं भवति। इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः भवति। तर्हि उखाश्रंस इति तत्र अस्ति। उखाश्रंस इत्यस्य तत्र कित् प्रत्ययः परे अस्ति। तर्हि अनिदितां हल उपधायाः किङिति इति एकं सूत्रं। किं सूत्रम्? अनिदितां हल उपधायाः किङिति। एतत् सूत्रं वयम् इतः पूर्वं दृष्टवन्तः दृष्टवन्तः इत्येव स्मरामि। अनिदिताम् एवमस्ति। अनिदितां हल उपधायाः किङिति इति सूत्रम्। अनिदिताम् इति सूत्रमस्ति। अनिदित् इदित् यद् धातुः नास्ति हलन्तस्य अङ्कस्य तत्र अनिदित् हलन्तस्य अङ्कस्य उपधा नकारस्य किं भवति? कित् प्रत्यये परे नित् प्रत्यये च परे लोपः भवति। नकारस्य लोपः भवति इति नकारलोपविधायकं सूत्रम् अङ्कस्य इति। तत्र पश्यतु, स्रंस इत्यत्र यः अनुस्वारः दृश्यते तद् वस्तुतः नकारः। वस्तुतः नकारः एषः अनुस्वारः। तस्य यदा अनुस्वारः वस्तुतः नकारः अस्ति तर्हि तस्य नकारस्य लोपः भवति। तस्य नकारस्य लोपः भवति चेत् किं भवति? उखा स्र खा इति भवति। स उखास् अनन्तरं र उखास्रस् इति भवति। अनुनासिकः लुप्तः। तत्र नकारः लुप्तः। पूर्वानुसारः वस्तुतः अनुस्वारः इति अनुनासिकः अस्ति सः, तस्य लोपः भवति। सुप्रत्ययस्य लोपः भवति। उखास्रस् इति भवति। उखास्रस् इति भवति चेत् तत्र सुप्रत्ययस्य लोपः अपि जातः। उखास्रस् इति भवति। तर्हि इतः पूर्वं वयं यदा दृष्टवन्तः तदेव भवति। अस्माभिः वसु स्रंसु द्वंसु द्वंसु अनडुहां दः इति सूत्रेण तत्र सकारस्य स्थाने दकारादेशः भवति। दकारादेशः भवति चेत् उ खा स्र उखास्रद् इति भवति। उखास्रद् सूत्रं स्मरतु। वसु स्रंसु ध्वंसु अनडुहां दः इति सूत्रं। वयम् इतः पूर्वं तत् सूत्रं दृष्टवन्तः। इदानीमपि अहं दर्शितवान् आसम्। वसु स्रंसु ध्वंसु अनडुहां दः इति सूत्रेण तत्र सकारस्य स्थाने दकारादेशः भवति। तत्र पुनः वावसाने इति सूत्रेण चर्त्वे उखा उखास्रत् इति भवति। उखास्रत् इति भवति। उखास्रत् इति एकं रूपं भवति। अन्यथा किं भवति? यदि वावसाने इति सूत्रेण तत्र चर्त्वं नास्ति चेत् तत्र किं भवति? एवमपि रूपं भवति। एवमपि उखास्रत् इत्यपि रूपं भवति। रैट्, एवं रूपद्वयं भवति। उखास्रत् इत्यपि रूपमस्ति, उखास्रद् इत्यपि रूपमस्ति। तर्हि तत्र उखास्रत् उखास्रद् उखास्रसौ उखास्रसः इति सिद्धरूपं। यदा द्विवचनं बहुवचनं किञ्चित् ध्यानं यच्छन्तु। उखास्रत् उखास्रद् इति प्रथम एकवचनं। तदनन्तरं किं भवति? उखास्रसौ उखास्रसः सकारान्तशब्दः अस्ति खलु। उखास्रसौ उखास्रसः उखास्रसम् उखास्रसौ उखास्रसः इति सिद्धरूपं भवति तत्र। इति एकम् उदाहरणम्। अपरम् उदाहरणमस्ति, अग्रिममस्ति
तत्र द्वितीयम् उदाहरणं किमस्ति तत्र पश्यामः। पर्णध्वत् इति अग्रिमम् उदाहरणं। पर्णध्वत् इति अग्रिमम् उदाहरणं। पर्णध्वत् इत्यत्र कथं भवति? पर्णात् ध्वंसते, पर्णात् ध्वंसते इति अस्ति। ध्वंसु अवस्रंसने इति धातु। ध्वंसु अवस्रंसने इत्यर्थे एव धातुः अस्ति। यदा यदा वयं तथा पूर्वं दृष्टवन्तः तत्रापि एवमेव अस्ति। ध्वंसु ध्वंसु अवस्रंसने इति आत्मनेपदी धातु। तत्र पश्यतु, ध्वंसते, ध्वंसेते, ध्वंसन्ते इति सिद्धरूपं भवति। तत्र ध्वंससे, ध्वंसेथे, ध्वंसध्वे, ध्वंसे, ध्वंसावहे, ध्वंसामहे इति सिद्धरूपं भवति। ध्वंस धातु आत्मनेपदी, अकर्मक धातु सेट् इति अस्ति धातु। तत्र एवमस्ति। पर्णात् ध्वंसते, पर्णः नाम पान्, पत्ता। तस्मात् यद् किमपि पतति, पतति इति अस्मिन् अर्थे तत्र पर्णध्वत् इति रूपमस्ति। पर्णध्वत् इति भवति, समानमस्ति, अधिकभेदः नास्ति। पूर्वोक्तप्रकारेणैव अत्रापि यथा पूर्वं भवति पर्णात् ध्वंसते इति अहं लौकिकविग्रहं दर्शितवान्। अलौकिकविग्रहमस्ति पर्णात् इति अस्ति खलु। पर्णात् इति भवति चेत् अलौकिकविग्रहं समानं यथा पूर्वं दृष्टवन्तः। पर्ण ङसि इति ङसि भवति। तदनन्तरं ध्वंस इति धातु, ध्वंस इति धातु भवति। ध्वंस धातोः पुनः किप् प्रत्ययः भवति। एवम् अलौकिकविग्रहः, एवम् अलौकिकविग्रहः। तर्हि पर्ण इति तु यथा पूर्वम् अत्रापि आगच्छति। पर्ण इति वयम् इदानीम् यदा सर्वलोपाः भवन्ति तदनन्तरं पुनः एवं भवति। पर्णध्वंस इति भवति। रैट्, एवं प्रातिपदिकं भवति। पर्णध्वंस इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः पर्णध्वंस इति। तत्र पुनः यथा वयं पूर्वं दृष्टवन्तः, सुप्रत्ययस्य लोपः भवति। सुप्रत्ययस्य लोपः भवति चेत् पर्णध्वंस इत्येव अवशिष्येत। पर्णध्वंस इति अवशिष्येत। तस्मात् पुनः यदा तत्र अनिदिताम् इति सूत्रेण तत्र किं भवति? अनुस्वारस्य लोपः भवति। अनुस्वारस्य लोपः, अनुनासिकस्य लोपः भवति। पर्णध्वस् इति भवति। पर्णध्वस् इति स्थिते पुनः तत्र किं भवति? पर्णध्वस् इति स्थिते तत्र सकारस्य स्थाने किं भवति? वसुद्रं सुस्वं सु अनुडुहां च इति सूत्रेण तत्र दकारः भवति। दकारः भवति चेत् एवं भवति। पर्णध्वत् इति भवति। पर्णध्वत् इति भवति। इति एकं रूपं भवति पर्णध्वत् इति। पर्णध्वत् इति तत्र वावसाने इति सूत्रेण चर्त्वे पर्णध्वत् इति एकं रूपम्। अनन्तरं चर्त्वं नास्ति चेत् पर्णध्वत् इति एतत् द्वितीयम्। एवं पर्णध्वत्, पर्णध्वद् इति रूपद्वयं तत्र सिद्ध्यति। रूपद्वयं तत्र सिद्ध्यति। तत्र पर्णध्वत् इति सिद्धरूपं यथा पूर्वं तथा यदा वयं पूर्वम् उक्तवन्तः। पर्णध्वत्, पर्णध्वत्, पर्णध्वंसौ, पर्णध्वंसः, पर्णध्वंसं, पर्णध्वंसौ, पर्णध्वंसः इति एवं सिद्धरूपं भवति तत्र पूर्वप्रकारेण। इतोपि एकम् उदाहरणं तत्र अस्ति। वाहभ्रट् इति अस्ति खलु। वाहभ्रट् इति, वाहः नाम अश्वः, वाहः नाम अश्वः। वाहात् पतति, अर्थात् वाहात् भ्रंशते, वाहात् भ्रंशते, वाहात् भ्रंशते। समानमेव भ्रंशु अवस्रंसने इति धातु आत्मनेपदी। भ्रंशु धातु अवस्रंसने, त्रयाणामपि धातूनां समानार्थः। ध्वंस अवस्रंसने,
स्रंस अवसंसने भ्रंशु अवसंसने इति धातु। तत्र किं भवति एवमेव तत्रापि एवमेवम् अस्ति। वाह इति शब्दः, वाह इति शब्दः वाहात् इति अस्ति खलु, तस्मात् ङसि प्रत्ययः वाहाद् इति अस्ति, वाहाङसि। तदनन्तरं कः धातुः? भ्रंश धातुः। भ्रंश धातुः भवति भ्रंश धातुः। भ्रंश धातोः पुनः किप् प्रत्ययः। एवम् अलौकिक विग्रहः, एवम् अलौकिक विग्रहः। तत्रापि इदानीं एतस्य किप् प्रत्ययस्य लोपः भवति, ङसि प्रत्ययस्य। एतत् सर्वं यथा पूर्वं तत्र यथा पूर्वं तत्र प्रक्रिया भवति। वाह भवति, तदनन्तरम् अवशिष्येत भ्रंश इति अवशिष्य, अन्य सर्वं लुप्यते। वाह भ्रंश इति भवति, सुप्रत्ययः भवति। वाह भ्रंश सुप्रत्ययः भवति। वाह भ्रंश सुप्रत्यये सति तत्र पुनः किं भवति? अनिदिताम् इत्यादि नियमः अत्रापि भवति। तर्हि वाह भ्रंश इत्यस्य अनुनासिकस्य लोपः भवति। अनुनासिकस्य लोपः भवति चेत् किं भवति? वाह भ्रंश वाह भ्रश इति भवति। वाह भ्रश वाहभ्रश इति भवति। वाहभ्रश इति तत्र प्रथममपि कर्तुं शक्यते। तदनन्तरं सुप्रत्ययः अत्र क्रियते चेत् इतोपि वरं प्रथममेव वरं। वाहभ्रश सु इति भवति। वाहभ्रश सु इति भवति चेत् सुप्रत्ययस्य हल्ङ्यादिलोपः भवति। वाहभ्रश सु इति भवति। व्रश्च भ्रश्च सृज मृज यजराज भ्राज छशां शः इति सूत्रेण तत्र षकारः भवति। कस्य स्थाने? वाहभ्रश इत्यस्य सकारस्य स्थाने अनेन सूत्रेण। एतत् सूत्रं वयं बहुवारं दृष्टवन्तः। पूर्वमपि वयं चर्चायाम् अस्माकम् एतं सूत्रम् आगतं। किं सूत्रं? व्रश्च भ्रश्च सृज यज मृज यज राज भ्राज छशां शः इति सूत्रं भवन्तः द्रष्टुं शक्नुवन्ति। तदनन्तरम् एवम् एतेन सूत्रेण तत्र षकारादेशः भवति। षकारादेशः भवति। षकारादेशः भवति चेत् वाहभ्रश इति भवति। वाहभ्रश इति स्थिते षकारस्य स्थाने झलां जशोन्ते इति सूत्रेण तत्र किं भवति? वाहभ्रड इति भवति। डकारः भवति। वाहभ्रड इति रूपं भवति। एवम् अभवत् इदानीं रूपं वाहभ्रड। वाहभ्रड इति स्थिते तस्य वावसाने इति सूत्रेण तत्र चर्त्वं भवति। चर्त्वं भवति चेत् वाहभ्रट् इति रूपं भवति। वाहभ्रट् इति एकं रूपं। वाहभ्रट् इति एकं रूपम्। अपरं रूपं तु भवन्तः जानन्ति। यदा चर्त्वाभावपक्षे तु वाहभ्रट् इति रूपं भवति। इति रूपद्वयं तत्र वाहभ्रट् वाहभ्रड इति रूपद्वयं भवति। तत्रापि एवमस्ति। वाहभ्रट् वाहभ्रड, अनन्तरं वाहभ्रशौ वाहभ्रशः, वाहभ्रशं वाहभ्रशौ वाहभ्रशः, एवं वाहभ्रशा वाहभ्रड्भ्यां वाहभ्रड्भिः इत्यादि तत्र सिद्धरूपं भवति इति तत्र एवम्। एवं अन्यानि उदाहरणानि कृप्रत्ययान्त बहवः शब्दाः भवन्ति। यथा शास्त्रकृत् इति शब्दः। शास्त्रकृत्, शास्त्रं करोति इति कृ धातोः शास्त्रकृत् इति भवति। शास्त्रकृत् इत्यत्र तत्र तुकागमः भवति। शास्त्रकृत् ह्रस्वस्य पितिकृति तुक् इति तुकागमः भवति चेत् शास्त्रकृत् इति शब्दः भवति। शास्त्रं करोति इति तदेकम् उदाहरणमस्ति तस्य। शास्त्र एवं भवति खलु, शास्त्रकृत्।
शास्त्रकृत् शास्त्रं करोति तत्र तुकागमः अपि भवति यदा शास्त्रकृत् इत्यत्र तुकागमः ह्रस्वस्य पिति कृत् तुक् इति शास्त्रकृत् इति एकम् उदाहरणं शास्त्रं करोति इति एवं भिन्न उदाहरणानि वक्तुं शक्नुमः वयं यदा मधु मधुलेठी मधुलेठी इत्यर्थे मधुलिट् इति शब्दः अथवा मधुलिट् इति शब्दः भवति यदा मधुं यः आस्वादयति सः मधुलिट् भवति मधु आस्वादयति इति मधुलिट् अस्ति विषं भुङ्क्ते इति विषभुक् इत्यादि शब्दाः तत्र तस्य उदाहरणानि भवन्ति तत्र विषभुक् इत्यादि उदाहरणं अहं पश्यामि इदानीं वयम् अत्र तिष्ठामः अग्रिमसूत्रं वयं श्वः पश्यामः किम् अन्तः इति सूत्रमस्ति किञ्चित् विवरणमस्ति विवरणात्मकं सूत्रमस्ति किञ्चित् प्राथमिकं विवरणम् इदानीमपि कर्तुं शक्नोमि तत्र अन्तः इति अस्ति खलु धातु एकक्षरं किञ्चित् विवरणं करिष्यामि पूर्णं न भवति अन्तः इति लघुसूत्रम् अन्तः विवरणमस्ति अन्तः इति अस्ति प्रकरणस्य स्थानं पश्यतु अष्टमाध्यायस्य तत्र किं भवति चतुर्थाध्याये भवति नत्वविधायकप्रकरणमस्ति अष्टमाध्यायस्य चतुर्थपादे नत्वविधायकसूत्राणि भवन्ति यदा रसाभ्यां नवनसमानपदे अट्कुप्पाङ्गणं व्यवायेपि इत्यादि इत्यादि सूत्राणि पदान्तादना इत्यादि सर्वं तत्र भवति पदान्त तत्र अन्तः इति अस्ति तत्र भवत्याः प्रश्नः कश्चन प्रश्नः पृष्टः पयोमुखम् इति पयोमुच् भवति सत्यम् पयः मुञ्चति इति पयोमुक् इति शब्दः भवति रैट् अन्तः इति अस्ति तत्र एवमस्ति अनितेः इति अनुवर्तते अनितेः इति अनुवर्तते पश्यतु अनितेः इति सूत्रमस्ति तस्मात् अनितेः इति तत्र अनुवृत्ति तदनन्तरं पुनः एकक्षणम् अनितेः अनितेः इति सूत्रम् एकवारं पश्यतु रेफयुक्तात् उपसर्गात् परस्य अनुप्राणने धातोः नकारस्य तत्र नकारादेशः भवति इति अस्ति नकारादेशः भवति इति अस्ति तत्र रेफयुक्तात् इति एकक्षणम् एकक्षणं कृपया तिष्ठन्तु तत्र एवमस्ति एकक्षणं क्षम्यताम् अनितेः इति सूत्रमपि एकवारं द्रष्टव्यमस्ति तत्र किमस्ति रेफयुक्तात् उपसर्गात् परस्य अन् धातोः नकारस्य नकारादेशः भवति इति तत्र अनितेः इति तत्र उपसर्गात् परस्य इति अस्ति अनुप्राणने इति अदादिगणे पठितधातुः अस्ति तस्य नकारस्य नकारादेश विधायकं सूत्रमस्ति तत्र किम् अनितेः इति धातु अनितेः इति अस्ति तत्र अनुधातोः तत्र एवमस्ति अनुधातु अनिति इति धातु निर्देशः अस्ति तत्र तस्मादेव एतस्य अत्र अनुवृत्तिः अस्ति तदेकवारं द्रष्टव्यमासीत् अन्तः इति
तदनन्तरम् अनितेः उपसर्गात् इति अनुवर्तते, रसाभ्याम् इति अनुवर्तते। तर्हि किं भवति अत्रापि रेफयुक्तात् उपसर्गात् परस्य अन् प्राणने इति धातोः पदान्तनकारस्य नकारादेशः भवति इति। वस्तुतः एतत् सूत्रमस्ति खलु, तत्र पूर्वं तद् किं सूत्रमस्ति, पदान्तस्य इति सूत्रम् अस्ति खलु, पदान्तस्य इति। तत्र तस्य अपवादरूपेण एतत् सूत्रं भवति, तस्मिन् विषये अहं विवरणं करिष्यामि। पदान्तस्य इति सूत्रे नत्तु निषेधः अस्ति, पदान्तस्य नस्य नत्वं न इति नत्तु निषेधः अस्ति, तस्य अपवादरूपेण एतत् सूत्रमस्ति। अत्र पदान्तनकारस्य नकारादेशः विधीयते, पदान्तस्य नकारादेशः विधीयते अत्र। तर्हि पदान्तस्य इति सूत्रस्य अत्र किं भवति, अत्र नकारादेशः विधीयते इति अस्ति। तस्य एतस्मिन् विषये अहं श्वः वयम् एतस्य अवशिष्टं पश्यामः। तत् इदानीं वयम् अत्र तिष्ठामः। शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।